आत्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम अध पंचदशोऽध्यायः। अध पंचदशोऽध्यायः। पुरुषोत्तमयोगः। पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्रागुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृत्ता विषयप्रवाला अधश्च मूलाननुसन्तदानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येक ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् अशङ्कशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यदा प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंजय गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयति सूर्यः शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संज्ञाति वायुर्गन्धानि वाशय श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्विदं विमूढा नानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः
ज्ञानचक्षुषः पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनः शयनं यदन्तो योगिनः शयनं पश्यन्त्यात्मन्यवस्थितं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानः यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः नैनं पश्यन्त्यचेतसः यदादित्यकदं तेजः यदादित्यकरं तेजः जगद्भासयतेऽखिलं जगत्पाशयति अखिलं यच्चन्द्रमसि यच्चाग्नौ यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं तत्तेजो विद्धि मामकं गामाविचषभूतानि कामाविश्यस भूतानि कारयाम्यगमोजसा कारयाम्यगमोजसा पुष्णामि शौषधी सर्वाः पुष्णामि शौषधी सर्वाः सोमो भूत्वा रसात्मकः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः सर्वस्य सागं कृति सन्निविष्टो मत्तस्पृतिज्ञानमपोहनं च मत्तस्मृतिज्ञानमपोहनं च वेदै च सर्वैरहमेव वेद्यः वेदै च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं वेदान्तकृद्वेदविदेव सागं स्वामिमौ पुरुषौ लोके स्वामिमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षर साक्षर एव च क्षर सर्वाणि भूतानि क्षर सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते कूटस्थो अक्षर उच्यते उत्तम पुरुषस्त्वन्यः उत्तम पुरुषस्त्वन्यः परमात्मेत्युदाहृतः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य यो लोकत्रयमाविश्य विवर्तं व्ययीश्वरः बिभर्तव्य ईश्वरः यस्माक्षरं मतीतोऽहं यस्माक्षरमतिदोऽहम् अक्षरादपि चोत्तमः अक्षरादपि सोत्तमः अतोऽस्मि लोके वेदे च अदोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं जानाति पुरुषोत्तमं स सर्वविद् भजति मां स सर्वविद् भजति मां सर्वभावेन भारत सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ इदमुक्तं मया नघ एतद्भूत्वा बुद्धिमान् स्यात् एतद्भूत्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत कृतकृत्यश्च भारत हरिः ओं तत्सत् हरि ओं तत्सत् इति श्रीमद्भगवद्गीतासु इति श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः पञ्चदशोऽध्यायः हरिः ओं तत्सत् हरि ओं तत्सत् ॐ
శ్రీకృష్ణాయ పరమాత్మనే నమః. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. 12వ అధ్యాయం. అత ద్వాదశోऽధ్యాయः. అద ద్వాదశోऽధ్యాయः. భక్తియోగः. భక్తియోగः. అర్జున ఉవాచ. అర్జున ఉవాచ. ఏవం సతతయుక్తాయే. ఏవం సరదయుక్తాయే. భక్తా స్వాం పర్యుపాసతే. భక్తా స్వాం పర్యుపాసతే. ఏషాప్యక్షరమవ్యక్తం. ఏషాప్యక్షరమవ్యక్తం. తేషాం కే యోగవిత్తమాః. తేషాం కే యోగవిత్తమాః. శ్రీభగవానువాచ. శ్రీభగవానువాచ. మయ్యావేశ్య మనో గే మాం. మయ్యావేశ్యమనో ఏ మాం. నిత్యయుక్తా ఉపాసతే. నిత్యయుక్తా ఉపాసతే. శ్రద్ధయా పరయోభితాః. శ్రద్ధయా పరయోభేదాః. ते मे युक्ततमा मताः. ते मे युक्ततमा मताः. ये त्वक्षरं मनिर्देश्यम्. शरमनिर्देश्यम्. अव्यक्तं पर्युपासते. अव्यक्तं पर्युपासते. सर्वत्र गमचिन्त्यं च. कूटस्थमचलं ध्रुवम्. कूटस्थमचलं ध्रुवम्. सन्नियं गेन्द्रियग्रामम्. सन्नियम्येन्द्रियग्रामम्. सर्वत्र समबुद्धया. सर्वत्र समबुद्धयः. ते प्राप्नुवन्ति मामेव. ते प्राप्नुवन्ति मामेव. सर्वभूतैः ते रताः. सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम्. क्लेशोऽधिकतरस्तेषाम्. अव्यक्तासक्तचेतसाम्. अव्यक्तासक्तचेतसा. अव्यक्ता हि गतिर्दुःखम्. अव्यक्ता हि गतिर्दुःखम्. देहवद्भिरवाप्यते. देहवद्भिरवाप्यते. हि तु सर्वाणि कर्माणि. ये तु सर्वाणि कर्माणि. मयि सन्न्यस्य मत्पराः. मयि सन्न्यस्य मत्पराः. अनन्येनैव योगेन. अनन्येनैव योगेन. मां ध्यायन्त उपासते. मां ध्यायन्त उपासते. तेषामहं समुद्धर्ता. तेषामहं समुद्धर्ता. मृत्युसंसारसागरात्. मृत्युसंसारसागरात्. भवामि न शिरात् पार्थ. भवामि न शिरात् पार्थ. मय्यावेशितचेतसा. मय्यावेशितचेतसा. मय्येव मन आदस्व. मय्येव मन आदस्व. मयि बुद्धिं निवेशय. मयि बुद्धिं निवेशय. निवशिष्यसि मय्येव. निवसिष्यति मय्येव. ऊर्ध्वं न संशयः. अध ऊर्ध्वं न संशयः. अथ चित्तं समाधातुम्. अध चित्तं समाधातुम्. न शक्नोषि मयि स्थिरम्. न शक्नोषि मयि स्थिरम्. अभ्यासयोगेन ततः. अभ्यासयोगेन ततः. मामिच्छाप्तुं धनञ्जय. मामिच्छाप्तुं धनञ्जय. अभ्यासेभ्य समर्थोऽसि. अभ्यासेभ्य समर्थोऽसि. मत्कर्म परमो भव. मत्कर्म परमो भव. मदर्थमपि कर्माणि. मदर्थमपि कर्माणि. कुर्वन् सिद्धिम् अवाप्स्यसि. कुर्वन् सिद्धिम् अवाप्स्यसि. अदैतदप्यशक्तोऽसि. अदैतदप्यशक्तोऽसि. कर्तुं मद्योगमाश्रितः. कर्तुं मद्योगमाश्रितः. सर्वकर्मफलत्यागम्. सर्व
सर्वकर्मफलत्यागः ततः कुरु यदात्मवान् ततः कुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् ध्यानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ध्यानकर्मफलत्यागः ज्ञानकर्मफलत्यागः त्यागात् शान्तिरनन्तरम् त्यागाशान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् अस्वेत्वा सर्वभूतानां मैत्रः करुण एव च मैत्रकरुण एव च निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः समदुःखसुखक्षमी समदुःखसुसक्षमी सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः दृढनिश्चयया मय्यर्पितमनो बुद्धिः मय्यर्पितमनोबुद्धिः यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते क्षयः लोकान्नो द्विजते क्षयः हर्षामर्षभयोद्वेगैः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः अनपेक्षः सुदीर्दक्षः उदासीनो गतव्यतः उदासीनो गतव्यतः सर्वारम्भ परित्यागी सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि यो हृष्यति न द्वेष्टि न शोषति न काङ्क्षति न शोषति न काङ्क्षति शुभाशुभ परित्यागी शुभाशुभ परित्यागी भक्तिमान् यः स मे प्रियः भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च समशत्रौ च मित्रे च तथा मानापमानयोः तथा मानापमानयोः शीतोषसुखदुःखेषु शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टौ येन केनचित् सन्तुष्टो येन केनचित् अनिकेतस्थिरमधिः अनिकेतस्थिरमभिः